मातं सकलजीवराशिष अष्टैश्वर्यगुरुवागडाक्षत्यत्तमाकोणायरीं च शुक्रवारेः श्रीसुक्ताचनमुदकषेन्मार्गं हरिः ओं हिरण्यवर्णामरिणीं सुनप्रदां सन्त्रां हिरण्महीं लक्ष्मीं शादवेदोवापः कामजातवेदो लक्ष्मीं मनगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषाणः अश्वपूर्वामृतमत्याः स्तिनादप्रमोदिनी श्रियं देवे पक्मिने श्रीमादेवी चिदताहां तां सोऽस्मिन्निरण्यप्राहारां मात्रां गणदेवतां तत्रन्ये पक्मे स्थितां रत्नवर्णां त्वामियोत्पदे श्रियं चन्द्रां प्रवाहां यशसां गणन्तीं शुक्तारां तां पद्मिनीं चरणं प्रवत्य लक्ष्मीं सदां त्वामनेः आदित्यवर्णे तपसोदितासो वनस्पतिशोदुल्वः दशल्लां दक्षान्तमायान्तराख्या वाक्याः लक्ष्मीः वैमां देशकीर्तिं मणिना सह कालुराष्टुं ददातु मे श्रुतिवाहामलां ज्येष्ठां लक्ष्मीं आशयाम बोधं च सर्वं निर्मूलमेघात् सन्दत्वहां दुरादर्शां तपुष्टान्तरिक्षणीं ईश्वरीगं सर्वभूतानां स्वामित्वये श्रियं मनसः कामाविधिं वासः सत्यमहीमहे वशुरां रूपण्यस्य श्रेधाम्यसः कर्तमेन प्रजापत् सम्भकर्तमा श्रियं वासमे कुले मातरं पद्मानि माबाश्रुत्रे वशमे गृहे निशदेवी मातरस्य वासमे कुले अत्रां स्कर्निं चन्द्रां रन्महीं लक्ष्मीं जातवेदोमापः अत्रां स्कर्निमिष्टिं स्वर्णां मालिनीं सूर्यां रन्महीं लक्ष्मीं जातवेदोमापः समजातवेदो लक्ष्मीं मनगामिं विश्यामरण्यं कापो दास्योष्वा विन्देयं पुरुषाणं दत्मप्रिये पद्मे पद्मस्ते पद्मानि यत्नायदाक्षे विष्णुप्रिये विष्णुमनोनुकूले तत्पादमयी गणितत्वाः श्रियमसानामृतं पतञ्ची श्रियगच्छ्रियं ददाति सन्दत्तं वृषा प्रकृत्य सन्दत्तं सन्धीर्ये एवं वेदाः ॐ महादेव्यै च विद्महे विष्णुभक्तिं च धीमहि तन्नो लक्ष्मीं प्रचोदयात् शिवशिकोम्बो ॐ महादेव्यै च विद्महे विष्णुभक्तिं च धीमहि तन्नो लक्ष्मीं प्रचोदयात् यै महालक्ष्मी सकलसौभाग्यं मे देहि तावयाय नमः कावेरी उदीचन्द्रार्भाग्य आह्वाननायक्याय मङ्गलायै नमः अழைத்து வாழ்விப்பவள் கடாட்சமென்றும்